ଜୟ ଜଗନ୍ନାଥ। ଆପଣମାନଙ୍କର ଅନୁରୋଧ କ୍ରମେ ଆପଣମାନଙ୍କ ଆଗରେ ପଞ୍ଚଗବ୍ୟ ପ୍ରସ୍ତୁତିକରଣ ଉପସ୍ଥାପନ କରିବା ପାଇଁ ଯାଉଛି। ବିଶେଷ କରି ଯେଉଁ ବନ୍ଧୁମାନେ ମୋର ନୂଆ ନୂଆ ପୁରୋହିତ କାର୍ଯ୍ୟ କରୁଛନ୍ତି, ସେମାନଙ୍କ ପାଇଁ ଶିକ୍ଷଣୀୟ ହେବ। ଶୁକ୍ଳେନ ରସଜାଶ୍ଚୈବ ଲିଖ୍ୟତେ ଷଟ୍କୋଣମଣ୍ଡଳ ସ୍ଥାପୟତେ ସପ୍ତପାତ୍ରାଣି ଷଟ୍କୋଣେଷୁ ଚ ମଧ୍ୟତ ଗୋମୂତ୍ରମ ଗୋମୟମ କ୍ଷୀରಂ ଦଧି ସର୍ପି କୁଶୋଦକಂ ପଞ୍ଚଗବ୍ୟମିଦମ ପ୍ରୋକ୍ତಂ ପବିତ୍ରಂ କାୟାଶୋଧନಂ। ମହକର୍ମ ସମୁକର୍ତ୍ତୁಂ ପ୍ରାୟଶ୍ଚିତମ ସମାଚରେତ୍ ପୂର୍ବେ ଦୁର୍ବେ ପକୁର୍ବିର୍ତ ସାୟାହ୍ନେ ବା ପରାହ୍ନକେ। ତତଃ ଷଟ୍କୋଣମଣ୍ଡଳେ ପୂର୍ବାଦି ଦକ୍ଷିଣ କ୍ରମେଣ ପଞ୍ଚଗବ୍ୟ ଦ୍ରବ୍ୟାଣି ପୃଥକ ପୃଥକ ମନ୍ତ୍ରେଣ ଅଭିମନ୍ତ୍ର୍ୟ ମଧ୍ୟପାତ୍ରେ ଯଥୋକ୍ତ ଦ୍ରବ୍ୟାଣି ପୂରୟେତ୍। ପ୍ରତ୍ୟେକಂ ବୀକ୍ଷଣାଦୀନାಂ ସଂସ୍କୃତ୍ୟ ଦର୍ଭନିର୍ମିତା ବେଣୀಂ କୃତ୍वा ପ୍ରତ୍ୟେକಂ ପୃଥକ ପୃଥକ ଅଭିମନ୍ତ୍ରୟେତ୍। ॐ भूर्भुवस्व तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ नमो नारायणाय। इति गोमूत्रं गोमयं। वं गन्धद्वारमदुराधर्षं नित्यमपृष्टमकरेषिणीम् ईशोरीं सर्वभूतानां त्वामिहं पोहये श्रियम्। ॐ नमः भगवते वासुदेवाय। इति गोमयं। ततः क्षीरम्। ॐ आप्याय सों समेतु तेः विश्वतो सोमो वृष्ण्या भवाभाजस्य संगथे। ॐ सङ्कर्षणाय नमः। इति क्षीरं। ततः दधि। ॐ दधिक्रावणम् अकारिशं जीर्णो रसस्य वाजिनः सुरभीनो मुखाकरात् प्रणयागुं सितारिसात्। ॐ आं प्रद्युम्नाय नमः। इति दधि। ततः घृतम्। ॐ तेजसि शुक्रमस्य मृतमसि धामनमसि प्रियं देवानां मनाधृष्टं देवयजनम्। ॐ आं अनिरुद्धाय नमः। इति घृतम्। ततः कुशोदका। ॐ देवस्य त्वां सविर्तुवः प्रसवेशिनो बाहुभ्यां पृष्णो हस्ताभ्यां। ॐ त्रिविक्रमाय नमः। इति कुशोदकं मध्यपत्रे सर्वम् एकीकृत्यं तान् सर्वान् कुशेन अनामिकाङ्गुष्ठाभ्यं धृत्वा प्रणवेन निमन्थयेत्। सर्व एकीकरणम्। ॐ अनुष्ठुवः ऐळमेळान् मन्थिमन्थिनः एकविंश एकविंशा धैराजं विश्वामित्र ऋषिः प्रजापति गृहीत्वया त्वय्यामन्न गृह्णामि प्रजाभ्याम्। ॐ गायत्रणत्वा छन्दन् समन्थामि। ॐ त्रैष्टुभिन्नत्वा छन्दन् समन्थामि। ॐ जागत्यनत्वा छन्दन् समन्थामि। पुनः गायत्री मन्त्रेण सप्तवारमभिमन्त्रयेत्। ॐ भूर्भुवस्य तस्य पितृवरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। ॐ भूर्भुवस्य तस्य पितृवरेण्यं भर्गो देवस्य धीमहि धियो न प्रचोदयात्। एषः सप्तवारभिमन्त्रयेत्। ततः पञ्चगव्य भक्षणं प्रमाणम् अग्रमग्रमचरन्तीनां मोषधीनां रसंवने तासां वृषभपत्नीनां पवित्रं कायशोधनम् इति अभिमन्त्र्य पञ्चगव्य त्रिधा विभज्य प्रथम भागम पूजा होम प्रायश्चित निमित्त संरक्ष्य द्वितीयम भागेन ॐ खिं नृसिंहाय नमः इति मनसा विचिन्त्य ॐ विद्याविधिः समाप्यते बहिर्सा बहिरिन्द्रियं जुपेन जुपाप्यते प्रणीतो अग्निरग्निना इति मन्त्रेण कुण्डमण्डपादीन् प्रक्षिपयेत्। तृतीय भागं यजमानं भक्षयेत्। ततः पञ्चगव्यभक्षणाय ब्राह्मणपक्षेः ब्रह्मतीर्थेन व्रतिः प्रणवोच्चारणः पूर्वकं पञ्चगव्य त्रिवारं भक्षयेत्। ततः शूद्रादिपक्षे देवतीर्थेन केशवाय नमः, नारायणाय नमः, माधवाय नमः चिन्तयित्वा पञ्चगव्य त्रिवारं भक्षयेत्। पञ्चगव्य पानान्तरणं कुशोदकेन ମାର୍ଜନ। ଏହିପରି ଭାବରେ ପଞ୍ଚଗବ୍ୟ ପୃଥକ ପୃଥକ ଅଭିମନ୍ତ୍ରଣ କରି ପୂଜା, ମାର୍ଜନ, ଭକ୍ଷଣ ପାଇଁ ତିନି ଭାଗରେ ବିଭକ୍ତ କରି ରଖିବେ। ଆଶା କରୁଛି ଏହି ଭିଡ଼ିଓ ମାଧ୍ୟମରେ କିଛିଟା ମାତ୍ରାରେ ସଂକ୍ଷିପ୍ତରେ ପହଞ୍ଚାଇ ପାରିଛି। ଜୟ ଜଗନ୍ନାଥ।